श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य तृतीये पादे दशमम् अधिकरणम् एवमेव एकादशम् अधिकरणमपि मिलित्वा वर्तते। अत्र पृथक् अधिकरणनिर्देशः अपि अस्ति। लोकवेदाधिकरणमिति एकम् अधिकरणम्, अनन्तरम् आकृत्यधिकरणम् इति अग्रिमाधिकरणम्। उभयोः पृथक् निर्देशः अपि वर्तते। यदि पृथक् निर्देशः क्रियेत तर्हि दशमम् अधिकरणं लोकवेदाधिकरणम्, एकादशम् अधिकरणं वर्तते आकृत्यधिकरणम् इति। क्वचित् ग्रन्थेषु मिलित्वा उभयोः एकत्र उल्लेखः कृतः, तदानीं तु वर्णकान्तरम् इति भवति। प्रथमं वर्णकं लोकवेदाधिकरणं, द्वितीयं वर्णकम् आकृत्यधिकरणम् इति अस्य अधिकरणस्य स्वरूपं वर्तते। अत्र वर्णकद्वयम् अस्ति इति उच्यते। तर्हि विषयनिरूपणमपि द्विविधं भवति। कथम् इत्युक्ते आदौ लोकवेदाधिकरणं तदारच्यते। अस्मिन् अधिकरणे विषयः कः इत्युक्ते लोके विद्यमानाः ये शब्दाः ते एव वेदेऽपि वर्तन्ते अथवा लोकापेक्षया भिन्नाः शब्दाः वेदे वर्तन्ते इति वा इति संशयः। ते एव शब्दाः लोके ये वर्तन्ते ते एव शब्दाः वेदेऽपि वर्तन्ते अथवा न इति संशयः। एवमेव शब्दाः यदि लोके विद्यमानाः एव वेदेऽपि वर्तन्ते इति उच्येत तर्हि अर्थः अपि स एव वा अथवा भिन्नः अर्थः वा इति अर्थविषयकः संशयः अपि वर्तते। अयं विषयः कुत्र विचारितः इत्युक्ते लोकवेदाधिकरणे प्रथमवर्णके विचारः अयं कृतः वर्तते। किमर्थम् अयं विषयः विचारितः इत्युक्ते नवमे अधिकरणे, पूर्वस्मिन् अधिकरणे व्याकरणस्मृतेः प्रामाण्यं साधितम्। कया रीत्या व्याकरणशास्त्रं प्रमाणम् इति निरूपितम् इति चेत् साधु असाधु शब्द निर्णयद्वारा, निर्णायकत्वेन व्याकरणशास्त्रस्य प्रामाण्यं वर्तते इति साधितम्। तर्हि नवमे अधिकरणे शब्दविषयकः विचारः कृतः वर्तते। झटिति अस्माकं बुद्धौ अर्थः उपस्थितः भवति। शब्दः उपस्थितः चेत् अर्थः झटिति उपस्थितः भवति। कुतः? द्वयोः सम्बन्धः अस्ति इति कृत्वा। वागर्थाविव सम्पृक्तौ इति उच्यते किल पार्वती परमेश्वरयोः विषये। किमुच्यते? यथा शब्दं विना अर्थः न तिष्ठति, अर्थं विना शब्दः। एकस्य दर्शने श्रवणे अपरस्य सम्बन्धिनः अर्थस्य वा अथवा अर्थ उपस्थितौ शब्दस्य वा उपस्थितिर्भवति। एकसम्बन्धि ज्ञानम् अपरसम्बन्धि स्मारकम् इति उच्यते किल, तद्वत्। तर्हि शब्दविषयकः विचारः प्रवृत्तः चेत् झटिति अग्रे अर्थः उपस्थितः भवति। सः अर्थः कः अस्ति इत्युक्ते घटशब्दस्य घटव्यक्तिः अर्थः वा अथवा घटत्वम् इति यः धर्मः जातिः विशेषणम् उच्यते सः अर्थः वा इति संशयः भवति। कुतः? शब्दविषयकः विचारः दृष्टः चेत् अर्थः उपस्थितः इति उक्तं। सः अर्थः कः अस्ति अस्मिन् शास्त्रे? कीदृश अर्थः दृश्यते इति प्रश्नः। अयं विषयः इत्युक्ते अर्थः कः?
जातिर्वा उत व्यक्तिर्वा अथवा जातिविशिष्टव्यक्तिर्वा इति यः संशयः, अयं संशयः कस्मिन् अधिकरणे वर्तते इत्युक्ते द्वितीयवर्णके अथवा एकादशाधिकरणे आकृत्यधिकरणे अयं विषयः विचारितः। किमर्थं संग्रहरूपेण आदौ एव अधिकरणविषयाः उच्यन्ते इति चेत् संगतिनिरूपणाय। नवमाधिकरणस्य एवं एकादशाधिकरणस्य अर्थात् द्वितीयवर्णकस्य च संगतिः वक्तव्या, न तु मध्ये विद्यमानस्य। अर्थात् नवमाधिकरणे शब्दः विचारितः, शब्दविषयकः विचारः कश्चन, साधु असाधु शब्द प्रयुक्तः विचारः कृतः, झटिति प्रसंगात् अर्थः अधुना विचार्यते, उपस्थितः वर्तते इत्यतः। अतः नवमाधिकरणेन सह एकादशाधिकरणस्य प्रासंगिकी संगतिः अस्ति द्वितीयवर्णकस्य। तर्हि मध्ये विद्यमानं यत् दशमम् अधिकरणं लोकवेदाधिकरणं, तस्य अधिकरणस्य केन सह सम्बन्धः? पूर्वेन नवमाधिकरणेन वा अग्रे विद्यमानेन एकादशाधिकरणेन वा इति चेत् अग्रे विद्यमानेन सह सम्बन्धः। कः सम्बन्धः, का संगतिः अस्ति इति चेत् पश्यन्तु, अर्थविषयकः विचारः आकृत्यधिकरणे प्रवर्तते इति किल उक्तम्। तादृशविचारः कदा प्रवर्तेत इति चेत् लोके विद्यमानः यः शब्दार्थः स एव अर्थः लोके विद्यमानशब्दानामपि। अर्थात् लोके गोशब्दस्य गौः अर्थः। यदि गोशब्दस्य वेदे अन्यः अर्थः स्यात् तर्हि शब्दार्थः कः, वेदे विद्यमानशब्दस्य अर्थः वा लोके विद्यमानशब्दस्य अर्थः वा कः इति विचारः एव न प्रवर्तेत, न प्रसज्येत। कुतः? लोके विद्यमानः अर्थः अन्यः, शब्दस्य अर्थः, वेदे विद्यमानः अर्थः अन्यः चेत् किमर्थम् अयं विचारः व्यर्थः भवति। अस्माभिस्तु विचारः किमर्थं क्रियते इत्युक्ते वेदवाक्यार्थनिर्णयाय। तर्हि लोके शब्दस्य यः अर्थः स एव अर्थः, तस्यैव शब्दस्य वेदे विद्यमानशब्दस्य स एव अर्थः भवति चेदेव एतादृश विचारं कर्तुं वयं प्रभवामः। तर्हि अर्थः कः, जातिर्वा व्यक्तिर्वा जातिविशिष्टव्यक्तिर्वा इति विचारात् प्राक् अस्माभिः इदं साधनीयं वर्तते। किं साधनीयं वर्तते? लोके विद्यमानः यः शब्दः स एव शब्दः वेदेऽपि वर्तते। लोके गोशब्दस्य गौः अर्थः चेत् तथैव गोशब्दस्य वेदेऽपि अर्थः। तर्हि उभयोः अर्थशब्दयोः लोकसम्बन्धिनोः भेदः इत्युक्ते वेदापेक्षया अतिरिक्तत्वं वा, एवं लोके विद्यमानशब्दापेक्षया वेदे विद्यमानशब्दानाम् अतिरिक्तत्वं वा नास्ति इति आदौ साधनीयम्। तत् साध्यते चेदेव अग्रे अर्थः कः इति विचारः भवति। तत् साधयितुमेव इदं लोकवेदाधिकरणं प्रवृत्तम्। तर्हि इदम् अधिकरणम् अग्रिमाधिकरणे क्रियमान विचारस्य सहकारं करोति। तस्य उपोद्घाततया अग्रिमाधिकरणे निरूपणीय विषयस्य उपोद्घाततया इदम् अधिकरणं प्रवर्तते, लोकवेदाधिकरणं प्रवर्तते। तर्हि अग्रिमाधिकरणेन सह अस्य लोकवेदाधिकरणस्य का संगतिः अस्ति इति चेत् उपोद्घातसंगतिः वर्तते। तर्हि पश्यन्तु, पूर्वाधिकरणेन सह अर्थात् व्याकरणाधिकरणेन सह एकादशाधिकरणस्य आकृत्यधिकरणस्य का संगतिः अस्ति? प्रासंगिकी संगतिः अस्ति। एवं अग्रिमाधिकरणस्य एकादशाधिकरणस्य दशमाधिकरणेन सह का संगतिः अस्ति इत्युक्ते उपोद्घात संगतिः वर्तते इति संगतिनिरूपणाय एव आदौ अधिकरणयोः विषयः संगृहीतः वर्तते।
अधुना अस्माभिः इदम् अधिकरणं पठ्यते लोकवेदाधिकरणं प्रथमं वर्णकम् इति वा दशमम् अधिकरणम् इति वा यथा कथञ्चित् वक्तुं शक्यते, क्लेशो नास्ति। अधिकरणसंज्ञां दृष्ट्वा एव अत्र कीदृशः संशयः वर्तते इति ज्ञातुं वयं प्रभवामः। लोकवेद अधिकरणम् इत्युक्ते लौकिकः यः शब्दः लोके विद्यमानः स एव शब्दः वेदेपि अस्ति इति निरूपणार्थम् इदम् अधिकरणं प्रवृत्तं। तस्मात् अस्य अधिकरणस्य लोकवेदाधिकरणम् इति संज्ञा वर्तते। अत्र श्लोकद्वयं सङ्गृहीतं। प्रथमः श्लोकः लोके पद पदार्थौ यौ न तौ वेदेथवात्रतौ रूपभेदात् पदं भिन्नम् उत्तानादिभिदा स्फुटा वर्णैकत्वात् पदैकत्वं क्वाचित् की रूपभिन्नता प्रायिकेण पदैक्येन तदर्थैक्यं तथाविधम् इति। अस्य अर्थः कः इति अन्ते पश्यामः। आदौ वैदिकौ पदपदार्थौ लौकिकाभ्यां पंचमी विभक्त्यन्तं पदं लौकिकाभ्यां लौकिक शब्दापेक्षया इत्यर्थः। पदपदार्थाभ्याम् अन्यौ वैदिकौ पदपदार्थौ अन्यौ भिन्नौ रामः भिन्नः इति उच्यते चेत् झटिति कः प्रश्नः भवति? किमपेक्षया भिन्नः, कस्मात् भिन्नः अयम् इति प्रश्नः भवति। तद्वत् वैदिकौ पदपदार्थौ भिन्नौ अन्यौ इति उक्तं चेत् झटिति कः प्रश्नः भवति? किमपेक्षया? लौकिकापेक्षया लौकिकाभ्यां पदपदार्थाभ्याम् उभयोः संग्रहः। पदमपि अन्यदेव लौकिकापेक्षया वैदिकः शब्दः अन्यः अर्थोऽपि तथैव इत्यर्थः। कुतः का युक्तिः अत्र अस्ति चेत् रूपभेदात् शब्दस्वरूपभेदः एव सुस्पष्टः वर्तते। कथं? पदे तावत् रूपभेदः दृश्यते। कथमिति निरूपयति। आत्मशब्दः आकारादित्वेन लोके नियतः। पश्यन्तु, आत्मन् शब्दः, अत्र आकारः प्रथमवर्णः वर्तते लोके। आत्मानं बोधयितुम् अयं शब्दः प्रयुज्यते। लोके तु आत्मानं बोधयितुम् आत्मा इति कश्चन पदार्थः भवति किल, तं बोधयितुं कः शब्दः उपयुज्यते? आत्मा इति शब्दः न उपयुज्यते, किन्तु त्मना इति उच्यते। तर्हि रूपभेदः शब्दस्वरूपभेदः स्पष्टः। तदेव वदति आत्मशब्दः आकार आदित्वेन। आकारः आदिः यस्य शब्दः सः शब्दः आकारादिः। आकारादित्वेन लोके नियतः तथैव दृश्यते। येन केनापि पुरुषेण क्वचिदपि आत्मा आत्मा इति वक्तव्ये त्मा इति न वदति। येन केनापि पुरुषेण नोच्यते। आत्मशब्दः आकारादित्वेन लोके नियतः। वेदे तु क्वचित् आकाररहितः पठ्यते। कुत्र पठ्यते? एकं वाक्यं प्रदर्शयति। प्रयतं पुरुषं त्मना आत्मना इत्यर्थः। तर्हि शब्दस्वरूपभेदः स्पष्टः वर्तते। इतोपि एकम् उदाहरणं प्रदर्शयति। ब्राह्मणाः इति लोके वदन्ति, वेदे तु अन्यथा पठ्यते। कथं पठ्यते? ब्राह्मणासः पितरः सौम्यासः इति पठ्यते। ब्राह्मणासः पितरः, पितरः इति तु समानं वर्तते। सौम्याः इत्युच्यते, सौम्यासः इति वर्तते। रामः इति वक्तव्ये रामासः रामसः इति उच्यते चेत् कथं भवति? तथा अस्ति अत्र। तथा च शब्दभेदः स्पष्टं ज्ञायते इति एतावता निरूपितम्। भवतु अर्थभेदस्तु नास्ति किल। त्मना इत्युक्ते चेदपि एवं ब्राह्मणासः इत्युच्यते चेदपि अर्थस्तु समानः इति कदाचित् वदेत् सिद्धान्ती। पूर्वपक्षिणं दृष्ट्वा वदेत्। अतः पूर्वपक्षी जागरूकतया अर्थभेदमपि प्रदर्शयति। कुत्र? पश्यन्तु, अथर्व अर्थभेदोऽपि स्फुटः। कथं?
उत्ताना वै देवगवा वहन्ति इति श्रूयते। कः अर्थः? पश्यन्तु, लोके अस्माभिः दृश्यते किल, गावः कथं गच्छन्ति, एवं गच्छन्ति, तिर्यङ् गच्छन्ति, एवम् उत्तानाः इत्युक्ते एवं रूपेण नैव गच्छन्ति, एवमेव किल गच्छन्ति, एवं न गच्छन्ति। परन्तु अत्र किम् उच्यते? उत्तानाः इत्युक्ते एवं स्ट्रैट् इत्यर्थः। उत्ताना वै देवगवा वहन्ति इति श्रूयते वेदे। तर्हि अर्थभेदः वर्तते। तादृशः उत्तानगमनवती गौः न लोके गोशब्दस्य अर्थः। तर्हि अर्थभेदः स्पष्टः वर्तते। एवं किञ्चित् चिन्तयन्तु, गोशब्दस्य गौः अर्थः, तस्याः चतुष्पात्वं भवति। कदाचित् मम ग्रामे गोशब्दस्य यः मृगः अष्टपादवान् वर्तते स एव अर्थः इति उच्यते चेत् किं भवति? तादृशः पदार्थः नैव दृष्टः इत्येव किल उच्यते। तर्हि अर्थोऽपि भिन्नः, तद्वाचकः शब्दोऽपि भिन्नः। यदा अर्थभेदः दृश्यते तर्हि तद्वाचकः शब्दः अपि भिन्नः इत्येव अर्थः। तर्हि पश्यन्तु, गोशब्दस्य लोके अन्यः पदार्थः अर्थः, अन्या व्यक्तिः, चतुष्पात् यः एवं तत्र किं तिर्यङ्क् यः मृगः यः पशुः गच्छति स एव अर्थः। अत्र तथा नास्ति वेदे। तदेव वदति उत्ताना वै देवगवाः वहन्ति इति श्रूयते। मनुष्यगवास्तु अवाञ्छः वहन्ति। वेदे अनन्तरं द्वितीयम् उदाहरणम्, अत्रैव अर्थभेदं साधयितुं। वेदे वनस्पतिः इत्युक्ते वृक्षः हिरण्यपर्णः वर्तते। अस्माकं तु लोके तथा नास्ति। तथा च श्रूयते वेदे देवेभ्यो वनस्पते हवींषि हिरण्यपर्णं प्रतिवस्ते अर्थम् इति वर्तते। इति अर्थभेदः अपि स्पष्टः इति निरूपयति। तस्मात् लोकवेदयोः पदपदार्थौ अन्यौ इति प्राप्ते। एतावता पूर्वपक्षः। पूर्वपक्षः सम्यक् गृहीतः किल? अग्रे सिद्धान्तः ब्रूमः। ये एव लौकिकाः पदार्थाः ते एव वैदिकाः। आदौ पदार्थस्य अभेदत्वं निरूपयति। लोके यः पदार्थः शब्दार्थत्वेन गृहीतः स एव अर्थः वेदे अपि इति। कथं निरूपयति? निरूपणप्रकारः उच्यते। तथा हि वर्णानां तावत् नित्यत्वं प्रथमपादे साधितमेव। वर्णानां नित्यत्वं शब्दनित्यत्वाधिकरणे प्रथमाध्यायस्य प्रथमे पादे एव निरूपितं वर्तते। तर्हि भेदः, शब्दभेदः कथम् इत्युक्ते पुरुषभेदेन इति उच्यते। ध्वनिभेदः कथम् इति, यथा प्रयोक्तॄणां पुरुषाणां भेदे अपि एकैकस्य पुरुषस्य बहुकृत्व उच्चारण भेदे अपि ते एव अमीवर्णाः इति प्रत्यभिज्ञानात् वर्णैक्यम्। प्रत्यभिज्ञा एव तत्र नियामिका। कस्मिन् विषये? स एव अयं शब्दः न अन्यः इति शब्दनित्यत्व विषये प्रत्यभिज्ञा एव कारणम् इति प्रदर्शितं। तदेव पुनः स्मारयति। प्रत्यभिज्ञानात् वर्णैक्यं साधितं। तथा यानि लोके गवादि पदानि तान्येव वेदे अधीयमानानि इति अबाधित प्रत्यभिज्ञया पदैकत्वम् अभ्युपेयम्। कदाचित् एवं प्रश्नः भवेत्, शब्दनित्यत्वाधिकरणे वर्णानां विषये एव प्रत्यभिज्ञा प्रमाणेन वर्णैकत्वं साधितं, स एव अयं गकारः इति किल तत्र उक्तं, पदविषये नोक्तं किल इति प्रश्नः भवेत्। अतः उच्यते पदविषयेऽपि प्रत्यभिज्ञा समाना इत्युक्ते। पश्यन्तु, लोके गोशब्दः उक्तः, तादृशः एव शब्दे लोकेऽपि उक्तः। अत्र अस्माभिः पठितं किल, उत्ताना वै देवगवा वहन्ति इति।
तत्रापि गोशब्दः प्रविष्टः तस्य शब्दस्य पूर्वापेक्षया इत्युक्ते लौकिकगोशब्दापेक्षया भेदः नास्ति। कुतः नास्ति? प्रत्यभिज्ञा तथा अस्ति। इत्युक्ते लोके यः गोशब्दः दृष्टः स एव अयं शब्दः इति ज्ञानं वर्तते अस्माकं। तर्हि तदेव ज्ञानम् अर्थात् अनुभवः अत्र प्रमाणम्। यथा वर्णैकत्वे प्रत्यभिज्ञा प्रमाणम् इति निरूपितं तद्वत् अत्रापि पदैक्यत्वे पदस्य ऐक्येऽपि प्रत्यभिज्ञा एव प्रमाणम् इति उच्यते। तदेव अत्र उक्तं यानि लोके गवादिपदानि तान्येव वेदे अधीयमानानि इति अबाधित प्रत्यभिज्ञया पदैकत्वम् अभ्युपेयम्। अभ्युपेयम् इत्युक्ते अङ्गीकर्तव्यं ज्ञातव्यम् इत्यर्थः। तर्हि शब्दभेदः प्रदर्शितः किल त्मना ब्राह्मणा सह इति तस्य का गतिः इति चेत् वदति सिद्धान्ती त्मना देवासः देवाः इति वक्तव्ये देवासः इति इत्यादि पदभेदस्तु क्वचित् कः क्वचिदेव वर्तते इत्यर्थः न सर्वत्र क्वचित् एवं वर्तते भेदः तत्रापि अस्माभिः ज्ञातुं शक्यते मना इति तु आत्मा शब्दः एव एवं परिणतः इति ज्ञातुं शक्यते देवासः इत्यत्र देव शब्दः एव तथा अस्ति इति ज्ञातुं शक्यते अत्यन्तं तथा शब्दस्वरूप ज्ञानमेव न भवति अत्यन्तं भेदः इति नास्ति लोके विद्यमान देवापेक्षया देवशब्दापेक्षया अत्र देवास शब्दे तथा वैलक्षण्यं नास्ति शब्दस्वरूप ज्ञानमेव न भवति अयम् अत्यन्तं नूतनः शब्दः इति उच्यते वा तथा नास्ति क्वचित् किञ्चिदिव एकम् अक्षरम् अधिकं वा न्यूनं वा भवति तावदेव न एतावता बहुतर प्रत्यभिज्ञावगतं पदैक्यम् अपोढुं निराकर्तुं न शक्यते न इति आदौ एव वर्तते न शक्यते किं न शक्यते बहुतर प्रत्यभिज्ञा वशात् अवगतं पदैक्यम् अपोढुं निराकर्तुं न शक्यते एवम् अस्माकं प्रत्यभिज्ञा वर्तते किल तदेव पदमिति तत्रापि बहूनां पदानां विषये न तु द्वित्राणां पदानां विषये भेदः अस्ति इति कृत्वा सर्वेषामपि पदानां भेदः अङ्गीकर्तव्यः इति नियमो नास्ति तर्हि बहुतर प्रत्यभिज्ञावशात् ज्ञायमानं यत् पदैक्यं तत् अपोढुं निराकर्तुं न शक्यते पङ्क्त्यर्थः गृहीतः वा पुनः वदामि पश्यन्तु पूर्वपक्षिणा किम् उक्तं केषुचित् शब्देषु अक्षरं न्यूनं वा अस्ति अधिकं वा अस्ति अतः लोकशब्दापेक्षया वैलक्षण्यम् अस्ति इति सः अवदत् उदाहरणतया किं प्रदर्शितवान् पूर्वपक्षी लोके आत्मा इति उच्यते अत्र तु त्मना इति उच्यते लोके देवाः इति वदन्ति अत्र देवासः इति वदन्ति सकारं योजयित्वा वदन्ति एवं रूपेण भेदः अस्ति इति कः अवदत् पूर्वपक्षी अवदत् तदानीं सिद्धान्ती वदति भो पूर्वपक्षी भवता क्वचित् दृश्यमानं वैलक्षण्यम् उक्त्वा लोकापेक्षया वेदे विद्यमानाः शब्दाः भिन्नाः इति उच्यते इदं समीचीनं नास्ति कुतः शतपदानि गृहीतानि चेत् तत्र 90 शब्दाः समानाः वर्तन्ते 10 शब्दाः एतादृशाः भिन्नाः लोकापेक्षया शब्दस्वरूपे तत्रापि पश्यन्तु 10 शब्दाः भिन्नाः इति यद्यपि उच्यते अथापि तत्र अत्यन्तं भेदः नास्ति देव इति तु तथैव वर्तते अनन्तरं यः विसर्गः सः अत्र नास्ति अत्र असः इति अधिकं योजितः देवासः इत्यत्र ब्राह्मणशब्दः तथैव वर्तते सकारः विसर्गः अधिकः योजितः तर्हि यत्र भवता भेदः प्रदर्शते तादृशशब्दाः अपि अत्यन्तं न्यूनाः तत्रापि अत्यन्तं लोकापेक्षया वैलक्षण्यं नास्ति
अधुना विषयः गृहीतः वा? एवं एवं सिद्धान्ति उक्त्वा किं कथयति अन्ते, तर्हि पश्यतु, बहुतर प्रत्यभिज्ञानात् इत्युक्ते अधिकशब्दानां विषये लोके यथा वर्तन्ते तथैव अत्रापि शब्दाः वर्तन्ते इति ज्ञानमस्ति। बहुषु शब्देषु तथैव वर्तते, क्वचिदेव भेदः वैलक्षण्यं, तत्रापि सर्वांशेन वैलक्षण्यमिति नास्ति। किञ्चित् अक्षरम् अधिकं वा भवति, किञ्चित् न्यूनं वा भवति। एवमस्ति किल स्थितिः। अतः बहुतर प्रत्यभिज्ञानात् एवं रूपेण अधिक पदानां विषये लोके ये शब्दाः ते एव वैदिकाः इति ज्ञानमस्ति किल, तदेव ज्ञानं प्रत्यभिज्ञाज्ञानं, प्रत्यभिज्ञा इत्युच्यते। तादृश प्रत्यभिज्ञा बलात् भवता प्रत्यभिज्ञा बलात् किम् अवगम्यते? पदैक्यम् अवगम्यते। एवं किल, लोके विद्यमानानि यानि पदानि तान्येव अत्रापि वेदे वर्तन्ते इति पदैक्यम् अवगम्यते किल। अधुना प्रत्यभिज्ञा बलात् यत् पदैक्यम् अवगतं तस्य दूरीकरणं भवता कर्तुं न शक्यते। अर्थः गृहीतः वा अधुना? तदेव अत्र उक्तम्। न एतावता इत्यस्य कः अर्थः? क्वचित् भेदः केषुचित् पदेषु वर्तते इत्यतः तत्प्रदर्श्य बहुत्र अनुभूयमान प्रत्यभिज्ञा बलात् यत् ज्ञातं पदैक्यं तस्य दूरीकरणं कर्तुं न शक्यते इति वदति। न एतावता बहुतर प्रत्यभिज्ञया अवगतम् इति विग्रहः मिलित्वा पठामश्चेत् बहुतर प्रत्यभिज्ञावगतं पदैक्यम् अपोढुं शक्यं न अपोढुं शक्यम् इत्यर्थः। यदि अल्पतर वैलक्षण्यम् आदाय भेदः उच्यते भवता, तर्हि अन्यः दोषः भवति। कः दोषः? पश्यन्तु। अन्यथा सोऽयं देवदत्तः इति प्रत्यभिज्ञातं देवदत्त ऐक्यमपि देशादि भेदमात्रेण अपोद्येत। पश्यन्तु, मया अयोध्यायां रामः दृष्टः। अधुना चन्नपुर्यां पुनः स एव रामः कश्चन पुरुषः दृष्टः। तदानीं मम कीदृशी बुद्धिः भवति? अयोध्यायां यः दृष्टः रामः स एव अयम् इति प्रत्यभिज्ञा भवति किल। एवम् अस्माकं क्वचित् अनुभवः भवति, अवश्यं सर्वेषां भवति। पश्यन्तु, अधुना तत्र यः दृष्टः रामः तदपेक्षया अयम् अन्यः न वा? स एव। तत्र किं प्रमाणम् इति पृच्छामश्चेत् किं प्रमाणं प्रदर्शयामः वयं? प्रतिविज्ञामेव प्रदर्शयामः। तत्र यः दृष्टः स एव इति मम बुद्धिर्वर्तते, अहं स्मरामि इति बुद्धिः एव किल तत्र प्रमाणं। पार्श्वे विद्यमानः भवन्तं पृच्छति, कथं भवान् वदति अयोध्यायां दृष्टः रामः एव अयम् इति? तदानीं भवता किम् उच्येत? अहं स्मरामि भोः, तस्मिन् दिने तत्र मया अयं दृष्टः, अधुना स एव आगतः इति स्मरणं ज्ञानं तत्र कारणम् उच्यते। तद् ज्ञानमेव प्रत्यभिज्ञा इति शब्देन उच्यते। तर्हि अत्र प्रमाणं किं? प्रत्यभिज्ञा। तत्र पश्यन्तु भो, भवता यदुक्तं तत् सम्यक् नास्ति। अयोध्यायां दृष्टः, अधुना तु चेन्नै मध्ये भवता दृश्यते, देशभेदः अस्ति, अतः सः पुरुषः अयं न इति वक्तुं शक्यते वा? देशभेदमादाय। अथवा अयोध्यायां भवतां प्रातःकाले दृष्टः, अधुना रात्रौ दृश्यते, कालभेदः अस्ति, अतः भवता सम्यक् नोच्यते इति वक्तुं शक्यते वा? न शक्यते। यद्यपि तत्र कालभेदः अस्ति, देशभेदः अस्ति, अथापि मम प्रत्यभिज्ञा अस्ति भोः अयमेव इति। कालः किं करोति तत्र स्थित्वा? अयोध्यायां प्रातःकाले दृष्टः इति कृत्वा चन्नपुर्यामपि प्रातःकाले एव तस्य दर्शनं कर्तव्यमिति नियमः अस्ति वा? तथा किं नास्ति। यद्यपि किञ्चित् भेदः तत्र दृश्यते, कालः देशः इति,
अथापि स एव अयम् इति प्रत्यभिज्ञा बलात् अस्माभिः अङ्गीक्रियते। तर्हि प्रत्यभिज्ञा किं करोति? किञ्चिदिव भेदम् अस्ति चेदपि तत् सोढ्वा ऐक्यबुद्धिं जनयति। किं जनयति? ऐक्यबुद्धिं जनयति। किं प्रमाणं जनयति? प्रत्यभिज्ञाख्यं प्रमाणं ज्ञानं जनयति। तर्हि प्रत्यभिज्ञया क्वचित् किञ्चिदिव वैलक्षण्यम् अस्ति चेदपि ऐक्यबुद्धिः जायते एव। अयं विषयः सम्यक् गृहीतः किल? अधुना एतत् सर्वं निरूप्य सिद्धान्ती किं कथयति? यदि भवान् केषुचित् शब्देषु वैलक्षण्यं दृश्यते इति कृत्वा सर्वत्र लोकवेदशब्दयोः भेदः अस्ति इति वदिष्यति पूर्वपक्षी, तर्हि एतादृशस्थले सोऽयं देवदत्तः इत्यत्र स्थले अपि प्रत्यभिज्ञया देवदत्तैक्यम् अवगन्तुं न शक्येत इति कः कं वदति? पूर्वपक्षं प्रति सिद्धान्ति वदति। सम्यक्। पूर्वपक्षिणः अपि इदं नेष्टं। स्वयं देवदत्तः इत्यत्र पुरुषैक्यं तेनापि अङ्गीकृतमेव। अतः तथैव अस्तु इति न वदिष्यति, इष्टापत्तिं न वदिष्यति। कः पूर्वपक्षी? कुतः? तस्यापि तत्र पुरुषैक्यम् इष्टमेव। अत एव एतत् प्रदर्श्य वदति अन्यथा। अन्यथा इत्युक्ते किञ्चिदिव भेदः अस्ति इति कारणादेव प्रत्यभिज्ञया यद् ज्ञायते ऐक्यं तस्य निराकरणं यदि भवता उच्येत, प्रत्यभिज्ञा न अङ्गीक्रियेत, तर्हि अन्यथा सोऽयं देवदत्तः इति प्रत्यभिज्ञानं देवदत्तैक्यमपि देशादिभेदमात्रेण अपोद्येत। प्रत्यभिज्ञया यदवगतं देवदत्तैक्यं तद् अपोद्येत। इप्पडि आयिडुम् आपत्तिः उच्यते। आपत्तिः उच्यते चेत् कः अर्थः? यदि भवान् छत्रं विना गच्छति तर्हि वृष्टौ आर्द्री भविष्यत्येव इति चेत् कः अर्थः? तत् स्वीकृत्य गन्तव्यम् इति अर्थः। आपत्तिः उच्यते। एवं भवेत्। तत्रापि देवदत्तैक्यमपि किम् अपोद्येत। अतः एवं न वक्तव्यम् इत्यभिप्रायः। पङ्क्त्यर्थः सम्यक् गृहीतः किल? सम्यक्। पदैक्ये च अधुना एतावता सिद्धान्तिना पदैक्यत्वं साधितम्। इतः परम् अर्थैक्यं साध्यते। पदैक्ये च सिद्धे अर्थैकत्वम् अवश्यं भवति। अन्यथा वेदे पृथक् व्युत्पत्त्यभावात् यदि लोके विद्यमानः शब्दार्थः यः स एव वेदेपि शब्दस्य अर्थः इति नोच्यते चेत् कथं वेदशब्दस्य अर्थग्रहः भवति? पश्यन्तु, गोशब्दस्य गौः अर्थः इति लोके गृहीतं। कथं गृहीतम् इत्युक्ते ज्येष्ठाः पदपदार्थसङ्गतिं प्रदर्शयन्ति। अस्माभिर्वा किञ्चित् अन्वयव्यतिरेकाभ्यां केनचित् उपायेन ज्ञायते अस्य शब्दस्य अयमर्थः इति। यदि लोके विद्यमान शब्दापेक्षया वेदे विद्यमानः शब्दः अन्यः एव, तर्हि तस्य शब्दस्य अर्थः कः? कथं वा अस्माभिः ज्ञातुं शक्यते? कोऽपि पुरुषः अस्ति वा तत्र? वेदपुरुषः आगत्य वेदे गोशब्दस्य अश्वः अर्थः इति किञ्चित् वर्णयति वा? नैव वक्तुं शक्यते। कुतः? वेदः अपौरुषेयः, पुरुषनिर्मितः नास्ति। तर्हि कथं वेदे विद्यमान शब्द अर्थयोः संगतिर्भवेत्? नैव भवति इति दोषः। इति कः वदति? सिद्धान्ती वदति यदि भेदः उच्येत अर्थभेदः तर्हि एतादृश दोषः भवेत्। अतः किं वक्तव्यम्? अवश्यं लोके विद्यमानः यः शब्दार्थः स एव तत्रापि वर्तते। अन्यथा वेदे पृथक् व्युत्पत्त्यभावात् अबोधकत्वं प्रसज्येत, दोषः भवेत्। एतदेव अभिप्रेत्य उक्तं। किमुक्तं? लोकावगत सामर्थ्यः शब्दः वेदेपि बोधकः। लोके यः अर्थः अवगतः सामर्थ्यं, सामर्थ्यः इत्युक्ते अर्थः, शब्दार्थः, वाच्यार्थः वा
लक्ष्यार्थः वा कश्चन अर्थः शब्देन प्रतीयमानः अर्थः स एव शब्द तादृश अर्थबोधकः एव शब्दः वेदेऽपि भवति न तु अन्यः। तर्हि लोके गोशब्दस्य गौः अर्थः वा तथैव तत्रापि गोशब्दस्य गौः अर्थः। तर्हि उत्तान गवा इति किमपि उक्तं किल, तस्य का गतिः इति चेत् स तु अर्थवादः इति अग्रे वक्ष्यते। पश्यन्तु, स्वर यूप आहवनीयादि शब्दानां तदर्थानाञ्च अलौकिकत्वे अपि प्रसिद्ध पद समभिव्याहारात् व्युत्पत्तिः संभवति। अत्र अन्यः कश्चन विषयः, आहवनीयः अग्निः इत्युच्यते किल, लोके अग्निः ज्ञायते, आहवनीयत्वं कथं ज्ञायते? यदि लोके विद्यमानः शब्दः एव वेदेऽपि अस्ति तर्हि तादृशशब्दानाम् अर्थः कथं गृह्येत? आहवनीयः स्वरुः इत्युच्यते। स्वरुशब्दस्य कः अर्थः? यूपच्छेदनावसरे कश्चन काष्ठभागः पतति प्रथमः, स एव स्वरुः इत्युच्यते। यूपशब्दः वा कः अर्थः? अधुना वयं किञ्चित् जानीमः, अस्माकं श्रौत प्रयोगपरिचयः किञ्चिदिव अस्ति, अतः जानीमः। यदि अत्यन्तं न जानाति कश्चन पुरुषः, तस्य समीपे गत्वा यूपो नाम कः इति चेत् कः किं वदेत्? नैव वक्तुं शक्नोति। अतः स्वरुशब्दस्य कः अर्थः, यूपशब्दस्य अर्थः कः, आहवनीयशब्दस्य अर्थः वा कः नैव ज्ञातुं शक्नुमः इति वदेत् पूर्वपक्षी। तस्य उत्तरं दीयते, तथा नास्ति भोः, यद्यपि एते शब्दाः अत्यंत अपरिचित अर्थबोधकाः, अथापि प्रसिद्ध पर समभिव्याहारात् एतेषाम् अर्थः कः इति ज्ञातुं वयं शक्नुमः इति वदति। स्वरु यूप आहवनीयादि शब्दानां तदर्थानाञ्च अलौकिकत्वे अपि प्रसिद्ध पद समभिव्याहारात् व्युत्पत्तिः संभवति। अर्थः गृहीतः किल? उत्तान विषये उच्यते, उत्तान वहन विषये। उत्तान वहनादिकं तु अर्थवादः। कदाचित् इदं सत्यम् इत्येव चिन्तयतु, देवगवाः उत्तानं वहन्ति इत्येव अस्तु। तत्र उत्तान शब्दस्य एवं गमनम् इति भवता कथं गृह्यते? उत्तान शब्दस्य लोके यः अर्थः तद् गृहीत्वा एव किल अधुना दोषारोपः क्रियते। तत् कथं देवगवाः एवं गच्छेयुः इति पृच्छते किल। एतादृश प्रश्नः किम् आधारीकृत्य पृच्छते? लोके विद्यमान उत्तान शब्दस्य अर्थं गृहीत्वा एव किल। अन्यथा भवता वक्तुं शक्यते वा, उत्तान गमनम् इत्युक्ते एवं गमनं लोके वेदेपि एवमेव गमनम् इष्टम् इति वक्तुं शक्यते वा? प्रश्नः अपि नैव भवति, अभिप्रायः गृहीतः वा? सर्वैः अभिप्रायः गृहीतः, प्रश्नस्य अभिप्रायः। அதாவது சப்தம் உத்தான சப்தமே லோகத்துல தான் அந்த அர்த்தம் தெரியுது அப்படிங்கறதுனால லோகத்தை வச்சு தான் வேதத்துல அந்த அர்த்தத்தை சொல்றீங்க. கேக்குறே பசு இப்படி போறதுன்னு கேக்குறியே, உத்தான சப்தத்துக்கு அர்த்தம் தெரிஞ்சுண்டு லோகத்துல அதை வச்சுதான் நீயே கேள்வி கேக்குற இப்படி போறதுன்னு. அந்த கேள்வியே நீ கேக்குறியே, வேதத்துல அர்த்தம் வேறு அப்படின்னு சொல்றதுக்கு நீ சொல்றியே, அதையே நீ வேத லோகத்தை வச்சுருந்தானே இப்ப கேக்குற. புரியுறது இல்லையா? இப்போ வாகனம்ன்ற சப்தத்துக்கு ஏதா கமனம் தூக்கிட்டு இருக்குன்னு தூக்கிட்டு போறதுன்னு அர்த்தம் இந்த இடத்துல. நதி வஹதி அப்படின்னு சொல்றோம் இல்லையா, தூக்கிட்டு போறதும் இல்ல, பிரவஹத்தின்னு அர்த்தம். அத போல उत्तान वहनादिकं तु अर्थवादः। तत्रापि यदि प्रश्नः पुनः भवता पृच्छेत तर्हि उत्तरम् इदमेव, किमिति, अस्तु वा तथा वहनं गमनं, तथापि उत्तानादि शब्दाः तदर्थाश्च लोकसिद्धाः एव, तस्मात् ये एव लौकिकाः पदपदार्थाः ते एव वैदिकाः इति सिद्धम्, सिद्धान्तेन उच्यते। अधुना श्लोकः पठ्यते। लोके पदपदार्थौ यौ पदपदार्थौ नतौ वेदे इति एकः पक्षः। तत्र संशय प्रदर्शन वेलायां
कोटिद्वयमुच्यते किल तत्र प्रथमा कोटिः यौ पदपदार्थौ लोके विद्येते न तौ वेदे अथवा अत्र तौ वेदेऽपि ते एव वा इति संशयः प्रदर्शितः। इतः परं पूर्वपक्षः रूपभेदात् पदं भिन्नं त्मना देवासः ब्राह्मणासः इति शब्दस्वरूपभेदः स्पष्टः ज्ञायते इति कृत्वा रूपभेदात् पदं भिन्नम् अधुना अर्थभेदः उच्यते। उत्तानादिभिदा स्फुटा अर्थभेदोऽपि स्फुटः वर्तते इति एतावता पूर्वपक्षः। सिद्धान्तः वर्णैकत्वात् पदैकत्वं प्रत्यभिज्ञा प्रमाणेन अत्र वर्णैकत्वं पदैकत्वं च वर्ण पदम् इत्युक्ते वर्णातिरिक्तं किञ्चित् नास्ति वर्णसमूहः एव पदम् अथापि पदैक्यमपि ज्ञायते एव। वर्णैकत्वात् पदैकत्वं क्वाचित् क्वचिदेव रूपभिन्नता त्मना इत्यादिषु प्रायिकेन पदैक्येन प्रायशः पदैक्यं वर्तते एव बहुशः भूयसः अतः तदर्थैक्यं तथाविधं तथैव यथा शब्दः समानः अतः अर्थोऽपि समानः एव इति अस्य अधिकरणस्य संग्रहः श्लोकद्वये कृतः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।